नमो नमः। नमो नमः। सर्वेषां स्वागतम्। संस्कृतम् अत्यन्तं सरला भाषा। संस्कृतेन सम्भाषणम् इतोपि सरलम्। वयं सर्वे अपि स्वल्पेन प्रयत्नेन नित्यजीवने संस्कृतस्य उपयोगं कर्तुं शक्नुमः। आगच्छन्तु, वयम् इदानीं संस्कृत सम्भाषणस्य अभ्यासं कुर्मः। मम नाम विश्वासः। मम नाम विश्वासः। भवतः नाम किम्? मम नाम उदयनः। उत्तमम्। मम नाम विश्वासः। भवतः नाम किम्? मम नाम श्रेयसः। उत्तमम्। मम नाम विश्वासः। भवत्याः नाम किम्? मम नाम प्रिया। भवत्याः नाम किम्? मम नाम शान्तला। उत्तिष्ठतु, उत्तिष्ठतु, पृच्छतु। भवतः नाम किम्? भवतः नाम किम्? मम नाम शशिधरः। भवतः नाम किम्? मम नाम उदयनः। उत्तिष्ठतु, उत्तिष्ठतु, पृच्छतु। भवत्याः नाम किम्? भवत्याः नाम किम्? मम नाम श्रीलक्ष्मी। भवत्याः नाम किम्? मम नाम प्रिया। उत्तमम्।